कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन्नोतिभिः श्रीदसादनम् ॐ श्रीमहागणाधिपतये नमः ॐ श्रीसरस्वत्यै नमः ॐ श्रीवेदपुरुषाय नमः ॐ श्रीदुर्गायै नमः ॐ श्रीगुरुभ्यो नमः हरिः ॐ अथ देव्या कवचम् ॐ अस्य श्रीचण्डी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजम् नवार्णो मन्त्रः शक्तिः दिग्बन्धदेवतास्तत्त्वम् श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन पारायणे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच यद्गुह्यम् परमम् लोके सर्वरक्षाकरन् नृणाम् यन्न कस्यचिदाख्यातम् तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमम् विप्र सर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृणुष्व महामुने प्रथमम् शैलपुत्री च द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमातेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रीति महागौरीति चाष्टमम् नवमम् सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणम् गताः न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापदम् तस्य पश्यामि शोकदुःखभयम् न हि यैस्तु भक्त्या स्मृता नूनम् तेषाम् वृद्धि प्रजायते ये त्वाम् स्मरन्ति देवेशि रक्षसे तान्न संशयः प्रेतसंस्थातु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्या क्रोधसमाकुलाः शङ्खम् चक्रम् गदाम् हरम् च मुसलायुधम् खेटकम् तोमरम् चैव परशम् पाशमेव च कुन्तायुधम् त्रिशूलम् च शार्ङ्गमायुधमुत्तमम् दैत्यानाम् देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थम् देवानाम् च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनी त्राहि माम् देवि दुष्प्रेक्षे शत्रूणाम् भयवर्धिनी प्राच्यान् रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेव तु वाराही नैऋत्याम् खड्गधारिणी प्रतीच्याम् वारुणी रक्षेद्वायव्याम् मृगवाहिनी उदीच्याम् पातु कौमारी ऐशान्याम् शूलधारिणी ऊर्ध्वम् ब्रह्माणि मे रक्षेदधस्ताद्वैष्णवी तथा एवम् दश दिशो रक्षेच्चामुण्डा शववाहना
जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामुद्योति नीरक्षे दुमामूर्ध्निव्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद् यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद्वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिःकण्ठे नलिकां नरकूबरी सन्धयो खड्गिनी रक्षेद्बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीषु च नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्तनौ रक्षेन्महादेवी मनःशोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रङ्गुदे महिषवाहिनी कट्यां भगवती रक्षे जानुनी विन्ध्यवासिनी जङ्घे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तैजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्तलवासिनी नखान्दंष्ट्राकराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मांसान्यस्थिमेदांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालामभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां क्षत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मधारिणी प्राणापानौ तथा व्यानमुदानां च समानकम् वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशकीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुपथा रक्षेन्मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी पदमेकं न गच्छेत्तु यदीच्छेच्छुभवात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं चिन्तयते कामं तन्तं प्राप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः
जीवेद्वर्षशतं साग्रमपमृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराख्येचराश्चैव जलजाश्चोपदेशिकाः सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राग्नस्तेजो वृद्धिकरं परम् यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते स शैलवनकाननम् तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ॐ इति वाराहपुराणे हरिहर ब्रह्म विरचितं देव्या कवचं सम्पूर्णम्। अथ अर्गला स्तोत्रम्। ॐ अस्य श्रीमदर्गला स्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन पारायणे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच। जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोऽस्तु ते। जयद्वन्दे विचामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवि काररात्रि नमोऽस्तु ते। मधुकैटभविद्रा विविधातृवरदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि महिषासुरनिर्नाशि भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि द्विषो जहि रक्तबीजवधे देवि चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि ययं देहि यशो देहि द्विषो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुभद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि द्विषो जहि चण्डिके सतदये त्वामर्चयन्तीह भक्तितः। रूपं देहि जयं देहि यशो देहि द्विषो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि द्विषतान्नाशं विधेहि बलमुच्छकैः। रूपं देहि जयं देहि यशो देहि द्विषो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियम्। रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुरशिरोरत्न निघृष्टचरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्दं जनं कुरु।
रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचंड दैत्य दर्पघ्ने चंडिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि प्रचंड दोर्दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवि भक्त जनोद्दाम दत्तानन्दोदयेऽम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशति संख्या वरमाप्नोति सम्पदाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशति संख्या वरमाप्नोति सम्पदाम् ॐ इति श्रीमार्कण्डेयपुराणे देव्या अर्गलास्तोत्रं सम्पूर्णम्। ॐ अथ कीलकम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन पारायणे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयप्राप्तिनिमित्ताय नमः सोमार्धधारिणे सर्वमेतद्विजानीयान्मन्त्राणामभिकीलकम् सोऽपि क्षेममवाप्नोति सततम् जाप्यतत्परः सिद्ध्यन्तुच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवि स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमिदम् शुभम् स्तोत्रम् वैचण्डिकायास्तु तच्च गुप्तम् चकारसः समाप्तिर्न च पुण्यस्य ताम् यथावन्नियन्त्रणा सोऽपि क्षेममवाप्नोति सर्वमेवन्न संशयः कृष्णायाम् वा चतुर्दश्यामष्टम्याम् वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थम् रूपेण कीलेन महादेवेन कीलितम् यो निष्कीलाम् विधायैनाम् नित्यम् जपति संस्फुटम् स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यततस्तस्य भयम् क्वापीह जायते नापमृत्युवशय्याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वानो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदम् प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वम् दुःप्रसादेन तेन जाप्यमिदम् शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यैयत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षस्तूयते सा न किञ्जनैः
ओम इति श्री देव्या कीलक स्तोत्रम संपूर्णम्। अथ श्री दुर्गा सप्तशती अथ प्रथमोऽध्यायः प्रथमचरित्रम्। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्री महाकाली प्रीत्यर्थे प्रथमचरित्रपारायणे विनियोगः ध्यानम्। ओम खड्गं चक्रगदेषु चाप परिघान् शूलं भुषुण्डीं शिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुम् मधुम् कैटभम्। ओम् नमश्चण्डिकायै। ओम् ऐं मार्कण्डेय उवाच सावर्णिस्सूर्यधनयो यो मनुकथ्यते शमः निशामय तदुत्पत्तिम् विस्तराद्वदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेन्दरे पूर्वम् चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजा पुत्रानि पौरसान् बभूव शत्रवो भूपा कोला विद्वंसिनस्तदा तस्य तैरभवद्युद्धमति प्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोला विद्वंसिभिर्जितः तद स्वपुरमायातो निज देशाधिपो भवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलम् चापहृतम् तत्रापि स्वपुरे ततः ततो मृगया व्याजेन हृतः स्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनम् वनम् स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णम् मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालम् च मुनिनादेन सत्कृतः इतश्चेतश्च विचरन्स्तस्मिन् मुनिवराश्रमे सोऽचिन्तयत् तदा तत्र मम त्वाकृष्टचेतनः मत्पूर्वैः पालितम् पूर्वम् मया हीनम् पुरम् हि तत् मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरहस्ति सदा मदः मम वैरिवशय्यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यम् प्रसादधनभोजनैः अनुवृत्तिम् ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्ययशीलैस्तैः कुर्वद्भिः सततम् व्ययम् सञ्चितः सोऽति दुःखेन क्षयम् कोशो गमिष्यति एतच्छान्यच्च सततम् चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकम् ददर्श सः स भ्रष्टस्तेन कस्त्वम् भो हेतुश्चागमनेत्रकः स शोक इव कस्मात्त्वम् दुर्मणा इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपते प्रणयोदितम् प्रत्युवाच सतम् वैश्य प्रश्रयावनतो नृपम् वैश्य उवाच
समाधिर्नाम वैश्योहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनलोभाद साधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहन्न वेद्मि पुत्राणाम् कुशला कुशलात्मिका प्रवृत्तिम् स्वजनानाम् च दाराणाम् चात्र संस्थितः किन्नु तेषाम् गृहे क्षेममक्षेमम् किन्नु साम्प्रतम् कथन्ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः राजोवाच यैर्निरस्तो भवाम् लुब्धैर्पुत्रदारादिभिर्धनैः तेषु किम् भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतम् वचः किम् करोमि न बध्नाति मम निष्ठुरताम् मनः यैः सन्त्यद्यपि तुस्नेहम् धनलुब्धैर्निराकृतः पतिस्वजनहार्दम् च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणम् चित्तम् विगुणेष्वपि बन्धुषु तेषाम् कृते मे निःश्वासो दौर्मनस्यम् च जायते करोमि कियन्न मनस्तेषमप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतम् मुनिम् समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा ऋतौ यथा न्यायम् यथार्हम् तेन संविदम् उपविष्टौ कथा काश्चिच्चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवं स्वामहम् प्रष्टुमिच्छाम्येदम् वदस्व तत् दुःखाय यन्मे मनसस्वचित्तायत्तताम् विना मम त्वम् गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाग्नस्य किमेतन्मुनिसत्तम अयम् च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथाहम् च द्वापप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवम् पृथक् पृथक् दिवान्धा प्राणिनः केचिद्रात्रा बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजा सत्यम् किन्तु तेन हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानम् च तन्मनुष्याणाम् यत्तेषाम् मृगपक्षिणाम् मनुष्याणाम् च यत्तेषाम् तुल्यमन्यस्ततो भयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गान् चावचञ्चुषणोक्षादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रसाभिलाषा सुवांसति लोभात् प्रत्युपकाराय नन्वेतान् किम् न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वम् जगदेतच्छराचरम् सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये
सा विद्या परमा मुक्तेर्हेतु भूता सनातनी संसार बंध हेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विजा यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बरा ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रा यदा विष्णुर्जगत्येकार्णवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुम् ब्रह्माणमुद्यतौ सनाभिगमले विष्णो स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा द्वावसुरौ चोग्रौ प्रसुप्तम् च जनार्दनम् तुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयान् विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसप्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानचार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवि जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषण्डी परिघायुधा सौम्या सौम्यतराशेष सौम्येऽभ्यस्त्वति सुन्दरी परा पराणाम् परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत्स्रष्टा जगत्पात्यर्थियो जगत् सोऽपि निद्रावशन्नीतकस्त्वां स्तोतुमिहेश्वरः विष्णुः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णो प्रबोधनार्था
निहाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहु हृदये व्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ तजगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सदृशे च तौ मधुकैटभौ दुरात्मानागतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुम् ब्रह्माणम् जनितोद्यमौ समुत्थाय ततस्ताभ्याम् युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरोऽस्मत्तो व्रियतामिति केशवम् श्रीभगवानुवाच भवेतामद्य मे तुष्टा मम वज्रावुभावपि किमन्येन वरेणात एतावद्धिवृतम् मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयम् जगत् विलोक्यताभ्याम् गदितो भगवान् कमले क्षणः आवाञ्जहिन यत्रोर्वीसलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभावमस्या देव्यास्तु भूय शृणु वदामि ते ऐं ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः मध्यमचरित्रम्। ॐ मध्यमचरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गाबीजम् वायुस्तत्त्वम् यजुर्वेदस्वरूपम् श्रीमहालक्ष्मीप्रीत्यर्थे मध्यमचरित्रपारायणे विनियोगः ध्यानम्। ॐ अक्षस्रक्परशुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकाम् दण्डं शक्तिमसिं च चर्म जलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च ददतीं हस्तैः प्रसन्नानणाम् सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यम् पराजितम् जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः ततः पराजिता देवा पद्मयोनिम् प्रजापतिम् पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तम् तयोस्तद्वन्महिषासुरचेष्टितम् त्रिदशा कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि।
वै विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वक्कथितं सर्वममरारिविचेष्टितम् शरणं वप्रपन्नास्मो वदस्तस्य विचिन्त्यता इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽधिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषाम् चैव देवानाम् शक्रादीनाम् शरीरतः निर्गतम् सुमहत्तेजस्तश्चैक्यम् समगच्छत अतीव तेजसः कूटम् ज्वलन्तमिव पर्वतम् ददृशुस्ते सुरास्तत्र ज्वाला व्याप्तदिगन्तरम् अतुलम् तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थम् तदभूर्नारी व्याप्तलोकत्रयम् विशा यदभूच्चाम्भवम् तेजस्तेनाजायत तन्मुखम् याम्येन चाभवन् केश बाहवो विष्णु तेजसा सौम्येन स्तनयोर्युग्मम् मध्यम् चैन्द्रेण चाभवत् वारुणेन च जङ्घोरूनितम् वस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्गतेजसा वसूनाम् च कराङ्गुल्य कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रितयम् जज्ञे तथा पावकतेजसा ध्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषाम् चैव देवानाम् सम्भवस्तेजसाम् शिवा ततः समस्तदेवानाम् तेजो राशिसमुद्भवा ताम् विलोक्यमुदम् प्रापुरमरा महिषार्धिताः शूलम् शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृत् चक्रम् च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खम् च वरुणः शक्तिम् ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापम् बाणपूर्णे तथेषु धी वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमोदण्डम् पाशम् चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालाम् ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिम् तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रम् तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशम् चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यम् च दंशनम् अम्लान पङ्कजाम् मालाम् शिरस्युरसि चापरम् अददज्जलधिस्तस्यै पङ्कजम् चातिशोभनम् हिमवान् वाहनम् सिंहम् रत्नानि विविधानि च ददावशून्यम् सुरया पानपात्रम् धनाधिपः शेषस्य सर्वनागेशो महामणिविभूषितम् नागहारम् ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिताननादोच्चैः साट्टहासम् मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकला लोकाः समुद्राश्च च कम्पिरे चचाल वसुधा चेलु सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीम् तुष्टुवुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षुब्धम् त्रैलोक्यममरारयः स
सन्नद्धाखिल सैन्यास्ते समुत्तस्थुरुदायुधा आक्मेददि दिक्रोधादाभाष्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः सददर्शो ततो देवीं व्याप्तलोकत्रयान्विषा पादाक्रान्त्यानत भुवं गिरीटोल्लिखिताम्बराम् शोभिता शेष पातराम् धनुर्ज्ञानिस्वनेन ताम् दिशो भुज सहस्रेण समन्ताद्व्याप्य संस्थिता ततः प्रवृते युद्धं दया देव्या सुरद्विषाम् शस्त्रास्त्रैर्बहुधा मुक्तैरादीपित दिगन्तरम् महिषासुरसेनानीश्चक्षुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुरः अयुतानां शतैः षड्भिर्बाष्कलो युयुधेरने गजवाजिसहस्रौघैरनेकैः परिवारितः मृतो रथानां कोट्या च युद्धे तस्मिन्नयुध्यता बिडालाख्योयुतानां च पञ्चाशद्भिरथायुतैः युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहैर्वृताः युयुधः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानां च मृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधः संयुगे देव्या खड्गैः परशपट्टिशैः केचिच्च चिक्षुपुश्शक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु देताम् हन्तुम् प्रचक्रमुः सापि देवी ददस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानया देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि कृतो कृतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विबहुताशनः निःश्वासान्मुचेयांश्च युध्यमानारणेऽम्बिका क एव सद्यः सम्भूता गणाशतसहस्रशः युयुधस्ते परशुभिर्भिन्दिपालासि पट्टिशैः नाशयन्तोऽसुरगणान् देवी शक्त्युपबृंहिताः अवादयन्दपटहान् गणाः शङ्खांस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघानमहासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यानकर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथितानि पातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरम् मुसलेन भृशम् हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराशरौघेन कृता केचिद्रणाजिरे शेनानुकारिणः प्राणान् मुमुचुस्त्रिदशार्दनाः केषाञ्चिद्बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्याम् महासुराः एकबाह्वक्षिचरणा केचिद्देव्याद्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिता कबन्धायुयुधुर्देव्या गृहीत परमायुधा
ननुतश्चापरे तत्र युद्धे दौर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथ नागाश्वैरसुरैश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्साहारणा शोणिदौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनान् क्षणेन तन्महासैन्यमसुराणाम् तथाम्बिका निन्ये क्षयम् यथा वह्निस्तृणदारुमहाशयम् स च सिंहो महानादमुत्रुजन्धुतकेसरः शरीरेभ्योमरारीणामसूनिव विचिन्वति देव्या गणैश्च तैस्तत्र कृतम् युद्धम् महासुरैः यथैषाम् ततुषुर्देवाः पुष्पवृष्टिमुचो दिवि ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः। पयोधराम् जपवटीम् विद्यामभीतिम् वरम् हस्ताब्जैर्दधतीम् त्रिनेत्रविलसद्भक्तारविन्दश्रियम् देवीम् बद्धहिमांशुरत्नमुकुटाम् वन्दे रविन्दस्थिताम् ॐ ऋषिरुवाच निहन्यमानम् तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरगोपाद्ययौ योद्धुमथाम्बिकाम् स देवीम् शरवर्षेण ववर्ष समरे सुरः यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जघानतुरगान् बाणैर्यन्तारम् चैव वाजिनाम् चिच्छेद च धनुः सद्यो ध्वजम् जाति समुच्छ्रितम् विव्याध चैव गात्रेषु छिन्नधन्वानमाशुकैः सच्छिन्नधन्वा विरथो हताश्वो हतसारथिः अभ्यधावद ताम् देवीम् खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजम् प्राप्य पपाल नृपनन्दन ततो जग्राह शूलम् स कोपादरुणलोचनः चिक्षेप च ततस्तस्तु भद्रकाल्याम् महासुरः जाज्वल्यमानम् तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा ददाप तच्छूलम् देवी शूलममुञ्चत तच्छूलम् च दधातेन नीतम् स च महासुरः हते तस्मिन् महावीर्ये महिषस्य समुपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिम् मुमोचाथ देव्यास्तामम्बिकादृतम्
पुङ्काराभिहतां भूमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरशूलं बाणैस्तदपि साक्षिणत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान्महीं गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिला वृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळाश निपातितः देवी क्रुद्धा गदा पातैश्चूर्णयामास चोद्धतम् बाष्कलम् भिन्दिपालेन बाणैस्ताम्रम् तथान्धकम् उग्रास्यमुग्रवीर्यम् च तथैव च महाहनुम् त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडारस्यासि नाकायात् पातयामास वैशिरः दुर्धरम् दुर्मुखम् चोभौ शिरैर्निर्णेयमक्षयम् एवम् संक्षीयमाने दुःस्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास ताङ्गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्याम् च विदारितान् वेगेन कांश्चिदवरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानेकमभ्यधावत सोऽसुरः सिंहम् हन्तुम् महादेव्या कोपम् चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यक्षुरक्षुण्णमहीतलः शृङ्गाभ्याम् पर्वतानुच्चाश्चिक्षेप च ननाद च वेगभ्रमण विक्षुण्णा महीतस्य व्यशीर्यत लाङ्गूलेनाहतश्चाभ्यप्लावयामास सर्वतः धृतशृङ्गविभिन्नाश्च खण्डम् खण्डम् ययुर्घणाः श्वासानिलास्ताश्चतशो निपे दुर्नभसोऽचलाः इति क्रोधसमाध्मातमापतन्तम् महासुरम् दृष्ट्वा सा चण्डिका कोपम् तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशम् दम्बबन्ध महासुरम् तत्याजमाहिषम् रूपम् सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत् तस्याम्बिका शिरः छिनत्ति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवाशु पुरुषम् देवी चिच्छेदसायकैः तम् खड्गचर्मणा सार्धम् ततः सोऽभून्महागजः करेण च महासिंहम् दञ्चकर्षजगर्ज च कर्षतस्तु करम् देवी खड्गेन निरकृन्दता ततो महासुरो भूयो माहिषम् वपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यम् सचराचरम् ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् पपौ पुनः पुनश्चैव जहासारुणलोचना ननर्द चासुरः सोऽपि बलवीर्यमजोद्धतः विषाणाभ्याम् च चिक्षेप चण्डिकाम् प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूरयन्ती शरोत्करैः उवाचलम् मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणम् मूढमधु यावत् पिबाम्यहम् मया त्वयि हरेत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातम् महासुरम् पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात्ततः अर्धनिष्क्रान्त एवासीत् देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरः तया महासिना देव्या शिर
शिरश्चित्वानि पातितः ततोहाहा कृतं सर्वं दैत्य सैन्यन्ननाशतत् प्रहर्षं च परं जग्मुः सकला देवतागणाः दुष्टुभुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नरतश्चाप्सरोगणाः ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्मे महिषासुरवधो नाम तृतीयोऽध्यायः। चतुर्थोऽध्यायः मध्यमचरित्रम् ध्यानम् ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम् सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति वीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तां दुष्टुः प्रणतिनम्र शिरोधरां सा वाग्भिप्रहर्ष पुलकोद्यमचारुदेहाः देव्यायया ततमिदं जगदात्मशक्त्या निःशेष देवगणशक्ति समूहमूर्त्या तामम्बिकामखिल देव महर्षि पूज्यां भक्त्या रतास्म विदधातु शुभानि सा नः यस्या प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भुवनेश्वलक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जातां त्वान्नता स्म परिपालय देवि विश्वम् किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणाधिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर्नग्नायसे हरिहरादिभिरव्यपारा सर्वाश्रयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्या समस्तसुरता समुदीरनेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणश्च च तृप्तिः दुरुच्चार्यसे त्वमथ एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्त समस्तदोषैर्विद्यासिसा भगवती परमा हि देवी शब्दात्मिकासु विमलर्घ्यजुषान्निधानमुद्गीथरम्यपदपाटवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारिहृदयैककृताधिवासा गौरी त्वमेव शिशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्रबिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतमातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कृपितं भ्रुकुटीकरालमद्यच्छशाङ्कसदृशच्छवियन्न सद्यः प्राणान् मुमो
च महिषस्तदतीव चित्रं वैर्जीर्यते हि कुपितान्धकदर्शनेन। देवि प्रसीद परमा भवति भवाय सद्यो विनाशेऽसि को भवति कुलानि। विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य। ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः। धन्यास्त एव निभृतात्मज भृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना। धर्म्यानि देवि सकलानि सदैव कर्माण्यत्यादृत प्रतिदिनं सुकृती करोति। स्वर्गं प्रयाति च ततो भवति प्रसादाल्लोकत्रये विफलदाननु देवि तेन। दुर्गे स्मृता हरसि भीतिमशेषजन्तो स्वस्थै स्मृता मतिमतीव शुभान् ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता। येभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापम्। सङ्ग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वेति नूनमहितान् विनिहंसि देवि। दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरानरिषुय प्रहिणोषि शस्त्रम्। लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रभूता इत्थं मतिर्भवति तेष्वपि तेति साध्वी। खड्गप्रभानिकर विस्फुरणैस्ततोऽग्रैः शूलाग्रकान्तिनिभेन दृशोऽसुराणाम्। यन्नागता विलयमंशुमदिन्दुखण्डयोग्यानन्तव विलोकयतां तदेतत्। दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतद विचिन्त्यमतुल्यमन्यैः। वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम्। केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र। चित्ते कृपा समनरिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि। त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा। नीता दिवं रिपुगणाभयमप्यपास्तमस्माकमुन्मदसुरारि भवन्नमस्ते। शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके। घण्टास्वनेन न पाहि चापज्यानिस्वनेन च। प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे। ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी। सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते। यानि चात्यर्थघोराणि तैरक्षांस्मांस्तथा भुवम्। खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके। करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः। ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः। अर्चिता जगदा धात्री तथा गन्धानुलेपनैः। भक्त्या नमस्तैस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता। प्राह प्रसाद सुमुखी समस्तान् प्रणतान् सुरान्। देव्युवाच प्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितम्। देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते। यदयन्निहतः शत्रुरस्माकं महिषासुरः। यदि चापि वरो देयस्त्वयास्माकं महेश्वरी। संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः। यश्च मर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलानने। तस्य वित्तर्थिविभवैर्धनदारादिसम्पदा। वृद्धये स्मत्प्रसन्ना त्वं भवेदाः सर्वदाम्बिके। ऋषिरुवाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः। तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा। इत्येतत्कथितं भूपसम्भूता सा यथा पुरा। देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी। पुनश्च गौरी देहात् सा समुद्भूता यथा भवत्। वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः। रक्षणाय च लोकानां देवानामुपकारिणी।
अश्वमयाख्यातं यथावत् कथयामि ते। ह्रीं ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः। नमस्तस्यै नमो नमः। या देवी सर्वभूतेषु
भूतेषु निद्रा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छाया रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जाति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धा रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्ति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दया रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टि रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृ रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रांति रूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततन्तस्यै व्याप्तिदेव्यै नमो नमः चितिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः सुरैः पूर्वमभीष्टसंश्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सानश्चु भहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धत दैत्यलापितैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौतो ये जाह्नव्यानृपनन्दना सा ब्रवीतान् सुरान् शुभ्रोर्भवद्भिस्तूयतेऽत्र का शरीरकोशतश्चास्या समुद्भूता ब्रवीच्छिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्या पार्वत्यानिसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः
ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काव्यास्ते स्त्री महाराज भासयन्ती हिमाचलम् नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काव्यसौदेवी गृह्यतां चासुरेश्वरा श्रीरत्नमति चार्वङ्गी द्योतयन्ती दिशस्त्विषा साधु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मनयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि साम्प्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठति तेऽङ्गने रत्नभूतमिहानीतं यदासीद्वेधसोद्भुतम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीन्दलोचाब्धर्मालामम्लानपङ्कजान् छत्रं देवारुणङ्गेः काञ्चनस्रामि तिष्ठति तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्कान्तिदानामशक्तिरीशत्वया हृता पाशःसलिलराजस्य भ्रातस्तव परिग्रहे निशुम्भस्याभिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सागत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने सा देवीं तां ततः प्राह श्रीलक्ष्मणं मधुरया गिरा दूत उवाच देवि दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताग्नः सर्वासु यः सदा देवयोनिषु निर्जिताखिल दैत्यारिस्वयदाः शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चैश्रवस सङ्गं तत्र निपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतान् त्वां देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयम् मां वा ममानुजं वापि निशुम्भमुरविक्रमम् भज त्वं चञ्चलापाङ्गि रत्नभूतासि वै यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रायेदं धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित्त्वयोदितं त्रैलोक्याधिपतिः शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत्प्रतिज्ञातं मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके स मे भर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो मा महासुरः मां जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयि त्वं देवि ब्रूहि ममाग्रतः
त्रैलोक्ये कः पुमांसि तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवि किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवानुसस्थुर्येषान्न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखम् सा त्वगच्छमयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षण निर्धूत गौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्त्वं गच्छमयोक्तन्ते यदेतत्सर्वमादृशः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्या दूत संवादो नाम पञ्चमोऽध्यायः। षष्ठोऽध्यायः उत्तरचरित्रम् ध्यानम् ॐ नागाधीश्वर विष्टराम्भनिफनोत्तम् सोरुरत्नावलीम् भास्वद्देहलताम् दिवाकरनिभाम् नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीरजकराम् चन्द्रार्धचूडाम् पराम् सर्वज्ञेश्वर भैरवाम् कनिलयाम् पद्मावतीम् चिन्तये ॐ ऋषिरुवाच इत्याकर्ण्यवचो देव्याः सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्टतः सक्रोधप्राह दैत्यानामधिपम् धूम्रलोचनम् हे धूम्रलोचनाशु त्वम् स्वसैन्यपरिवारितः तामानय बलात् दुष्टाम् केशाकर्षण विह्वलान् तत्परित्राणदः कश्चिद्यदि वो तिष्ठते परः सहम् दव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाग्नप्तस्ततः शीघ्रम् स दैत्यो धूम्रलोचनः मृतश्चष्ट्या सहस्राणामसुराणाम् धृतम् ययौ स दृष्ट्वा ताम् ततो देवीम् तुहिनाचल संस्तुताम् जगादोच्चै प्रयाहीति मूलम् शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवती मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षण विह्वलाम् देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेवम् ततः किं ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यधावत्तामसुरो धूम्रलोचनः पुङ्गारेणैव तम् भस्म साच्चकाराम्बिका ततः अत क्रुद्धम् महासैन्यमसुराणाम् तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो धृतसटक्कोपात् कृत्वा नादम् सुभैरवम् पपातासुरसेनायाम् सिंहो देव्या स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्य चाधरेणान्यान् स जघान महासुरान् केषाञ्चित्पाटयामास नखैः कोष्ठानि केसरी
तथा तल प्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्न बाहु शिरसकृतास्तेन तथा परे पपौ चरुधिरङ्कोष्ठादन्येषाम् धृतकेसरः क्षणेन तद्बलम् सर्वम् क्षयम् नीतम् महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलम् चक्षयितम् कृत्स्नम् देवी केसरिणा ततः शुकोपदैत्याधिपतिः शुम्भ प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्ड बलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयताम् लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्याम् हतायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिकाम् ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः। चरित्रम् ध्यानम् ॐ ध्यायेयम् रत्नपीठे शुककलपठितम् शृण्वतीम् श्यामलाङ्गीम् न्यस्तैकाङ्घ्रिम् सरोजे शशिशकलधराम् भल्लकीम् वादयन्तीम् कल्हाराबद्धमालाम् नियमितविलसच्चोलिकाम् रक्तवस्त्राम् मातङ्गीम् शङ्खपात्राम् मधुरमधुमदाम् चित्रकोद्भासि भाराम् ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्यतायुधाः ददृशुस्ते ततो देवी विशद्धासाम् व्यवस्थिताम् सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा ताम् समादातुमुद्यमम् चक्ररुद्यताः आकृष्टचापासिधरास्तथान्येतत्समीपगाः ततः कोपम् चकारोच्चैरम्बिका तानरीन् प्रति कोपेन चास्या वदनम् मषीवर्णमभूत्तदा भ्रुकुटीकुटिलाब्धस्य लरफलकादृतम् कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखड्गाङ्गधरा नरमाला विभूषणा वीपि चर्म परिधाना शुष्कमांसाति भैरव अतिविस्तारवदना जिह्वा ललन भीषणा निमग्ना रक्तनयना नादा पूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलम् पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधम् तुरघैरथम् सारथिना सह निक्षिप्य अग्रे दशनैश्चर्वयन्त्यति भैरवम् एकम् जग्राह केशेषु ग्रीवायामथ चापरम्
पादेनाक्रम्य चैवान्यमुरसान्यमुपोथयत्। तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः। मुखे हजग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां। ममर्द भक्षयच्चान्यानन्यांश्चाताडयत्तथा। असिनानि हता केचित् केचित् खट्वाङ्गताडिताः। जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा। क्षणेन तद्बलं सर्वमसुराणां निपातितम्। दृष्ट्वा चण्डोभिदुद्रावतां कालीमतिभीषणां। शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः। छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः। तानि चक्राण्यनेकानि विषमानानि तन्मुखम्। बभुर्यथार्कबिम्बानि सुबहूनि घनोदरम्। ततो जहासादिरुषा भीमं भैरवनादिनी। कालीकरालवक्त्रान्त दुर्दर्श दशनोज्ज्वला। उत्थाय च महासिंहं देवी चण्डमधावता। गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत्। अथ मुण्डोऽभ्यधावत्तां दृष्ट्वा चण्डं निपातितम्। तमप्यपात यद्भूमौ सा खड्गाभिहता मृषा। हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितम्। मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरम्। शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च। प्राह प्रचण्डाट्टः स मिश्रमभ्येत्य चण्डिकाम्। मया तवात्रौ बहृतौ चण्डमुण्डौ महापशु। युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि। ऋषिरुवाच तावानीतौ ततौ दृष्ट्वा चण्डमुण्डौ महासुरौ। उवाच कालीं कल्याणी ललितं चण्डिकावचः। यस्माच्चण्डं च मुण्डं च गृहीत्वा तमपागतः। चामुण्डेति ततो लोके ख्याता देवि भविष्यसि। ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्डवधो नाम सप्तमोऽध्यायः। युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम।
इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृपा घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत् धनुर्ज्या सिंह घण्टानाम् नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तन्निनादमुपश्रुत्य दैत्यसैन्यैः चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुह विष्णूनाम् तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाययुः यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणी साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यालम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशाङ्गषड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलम् रूपय्या बिभ्रतो हरेः शक्तिसाप्याययौ तत्र वाराही बिभ्रती तनुम् नारसिंहेन्द्रसिंहस्य बिभ्रती सदृशम् वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहती वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशा नो देवशक्तिभिः हन्यन्तामसुराः शीघ्रम् मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवाशितनिनादिनी सा चाह धूम्रजटिलमीषा नम पराजिता दूतत्वम् गच्छ भगवन् पार्श्वम् शुम्भनिशुम्भयोः ब्रूहि शुम्भन्निशुम्भम् च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभताम् देवाः सन्तु हविर्भुजः यूयम् प्रयात पातालम् यदि जीवितुमिच्छता बलाबले पादध चेद्भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मच्छिवाप्लिषितेन वः यतो नियुक्तो दौत्येन तया देव्या शिव स्वयम् शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशत्रुष्टिवृष्टिभिः ववर्षरुद्धतामर्षास्ताम् देवीममरारयः सा च तान् प्रहितान् बाणान् स्थूलशक्तिपरश्वधान् चिच्छेदलीलयाध्मात धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोतितांश्चारीन् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः ब्रह्माणी चाकरोत् शत्रून् येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान्यघान कौमारी तथा शक्त्यातिकोपना ऐन्द्री कुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथ्वा मृदिरौघप्रवर्षिणः
పిండ ప్రహార విధ్వస్తా దంశ్రాగ్రక్షత వక్షసః వారాహమూర్త్యా న్యపతశ్చక్రేణ చ విదారితాః నఖైర్విదారితాంశ్చాన్యాన్ భక్షయంతి మహాసురాన్. నారసింహీ చ చారాజౌ నాదా పూర్ణ దిగంబర చండాట్టహాసైరసురా శివదూత్యభిదూషితాః పేతు పృథివ్యాన్ పతితాంస్తాంశ్చ ఖాదాథసాయతా ఇతి మాతృగణం క్రుద్ధం మర్దయంతం మహాసురాన్. దృష్ట్వాభ్యుపాయైర్వివిధైర్నేషర్దేవారి సైనికాః పలాయన పరాన్ దృష్ట్వా దైత్యాన్ మాతృగణార్దితాన్ యోద్ధుమభ్యాయయౌ క్రుద్ధో రక్తబీజో మహాసురః రక్తబిందుర్యదా భూమౌ పతత్యస్య శరీరతః సముత్పతతి మేదిన్యాన్ తత్ప్రమాణస్తదాసురః యుయుధే స గదా పాణిరింద్రశక్త్యా మహాసురః తతశ్చైంద్రీ స్వవజ్రేణ రక్తబీజమతాడయత్ కులుషేనాహ తస్యాశు బహు శుస్రావ శోణితం సముత్తస్థుస్తతో యోధాస్తద్రూపాస్తత్పరాక్రమాః యావంతః పతితాస్తస్య శరీరాద్రక్తబిందవః తావంతః పురుషా జాతాస్తద్వీర్య బలవిక్రమాః తే చాపి యుధస్తస్త్ర పురుషా రక్త సంభవా సమం మాతృభిరత్యుగ్ర శస్త్రపాతాది భీషణం పునశ్చ వజ్రపాతేన క్షతమస్య శిరోయయ వవాహ రక్తం పురుషాస్తతో జాతాః సహస్రశః వైష్ణవీ సమరే చైనం చక్రేణాభిజగానః గదయా తాడయామాస ఐంద్రీ తమసురేశ్వరం వైష్ణవీ చక్ర భిన్నస్య రుధిరస్రావ సంభవైః సహస్రశో జగద్వ్యాప్తం తత్ప్రమాణైర్మహాసురైః శక్త్యా జఘాన కౌమారీ వారాహీ చ తథాసినా మాహేశ్వరీ త్రిశూలేన రక్తబీజం మహాసురం స చాపి గదయా దైత్యః సర్వా ఏవాహనః పృథక్ మాతృకోపసమావిష్టో రక్తబీజో మహాసురః తస్యాః తస్య బహుధా శక్తిశూలాదిభిర్భువి పపాతయో వై రక్తౌ హస్తేనా సంచతశోసురాః తైశ్చాసురా శృగ్సంభూతైరసురైః సకలం జగత్ వ్యాప్తమాసీత్ తతో దేవా భయమాజగ్మురుత్తమం తాన్ విషన్నాన్ సురాన్ దృష్ట్వా చండికా ప్రాహ సత్వరా ఉవాచ కాళీం చాముండే విస్తీర్ణం వదనం కురు మధ్యస్త్రపాత సంభూతాన్ రక్తబిందూన్ మహాసురాన్ రక్తబిందో ప్రతీచ్ఛత్వం వక్త్రేణానేన వేగినా భక్షయంతి చరణే తదుత్పన్నాన్ మహాసురాన్ ఏవమేష క్షయం దైత్యః క్షీణ రక్తో గమిష్యతి భక్ష్యమానాస్త్వయా చోగ్రాన చోత్పత్స్యంతి చాపరే ఇత్యుక్త్వా తాం తతో దేవీ శూలేనాభిజగానతం ముఖేన కాళీ జగృహే రక్తబీజస్య శోణితం తతో సా వాజఘానాథ గదయా తత్ర చండికాం న చాస్యా వేదనాం చక్రే గదా పాతోల్పికామపి తస్యాః తస్య దేహాత్ బహు శుస్రావ శోణితం యతస్తతస్తద్వక్త్రేణ చాముండా సంప్రతీచ్ఛతి ముఖే సముద్గతా యేస్య రక్తపాతాన్ మహాసురాః తాంశ్చ ఖాదాథ చాముండా పపౌ తస్య చ శోణితం దేవీ శూలేన వజ్రేణ బాణైరసిభిర్షిభిః జగాన రక్తబీజంతం చాముండా పీత శోణితం సపపాతమహీ పృష్ఠే శస్త్ర సంఘ సమాహతః నీరక్తశ్చ మహీపాన రక్తబీజో మహాసురః తతస్తే హర్షమతులమవా పుస్త్రిదశానృపా తేషాం మాతృగణో జాతో ననర్తా శృంవదోద్ధతః. ఓం ఇది శ్రీ మార్కండేయ పురాణే సావర్ణికే మన్వంతరే దేవీ మహాత్మ్యే రక్తబీజవధో నామాష్టమోధ్యాయః.
नमः। अथ नवमोऽध्यायः उत्तरचरित्रम् ध्यानम्। ॐ बन्धूककाञ्चन निभम् रुचिराक्षमालाम् पाशाङ्कुशौ च वरदान्निज बाहुदण्डैः बिभ्राणमिन्दुशकलाभरणम् त्रिनेत्रमर्धाम्बिकेशमनिशम् वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातम् भगवन् भवता मम देव्याश्चरितमाहात्म्यम् रक्तबीजवधाश्रितम् भूयश्चेच्छाम्यहम् श्रोतुम् रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चाधिकोपनः। ऋषिरुवाच चकारकोपमतुलम् रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानम् महासैन्यम् विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्ययासुरसेनया तस्याग्रतस्तता पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्ठपुटा क्रुद्धा हन्तुम् देवीमुपाययुः। आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुम् चण्डिकाम् कोपाकृत्वा युद्धम् तु मातृभिः। ततो युद्धमतीवासीत् देव्या शुम्भनिशुम्भयोः शरवर्षमतीवोग्रम् मेघयोरिव वर्षतोः चिच्छेदास्ताम् च रास्ताभ्याम् चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ। निशुम्भो निशितम् खड्ग चर्म चादाय सुप्रभम् अताडयन्मूर्ध्नि सिंहम् देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशु चिच्छेद चर्म चाप्यष्ट चन्द्रकम् छिन्ने चर्मनि खड्गे च शक्तिम् चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागताम् कोपाद्मातो निशुम्भोऽथ शूलम् जग्राह दानवः आयान्तम् मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविध्याथ गदासोऽपि चिक्षेप चण्डिकाम् प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशहस्तन्तमायान्तम् दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव सङ्क्रुद्ध प्रययौ हन्तुमम्बिकान् सरतस्थस्तथात्युच्चैर्गृहीत परमायुधैः भुजैरष्टाभिरतुलैर्व्याप्या शेषम् बभौ नभः तमायान्तम् समालोक्य देवी शङ्खमवादयत् ज्याशब्दम् चापि धनुषश्चकारातीव दुःसहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानाम् तेजो वदविधायिना ततः सिंहो महानादैस्त्याजितेभ महामदैः पूरयामास गगनम् गाम् तथैव दिशो दश ततः काली समुत्पत्य गगनम् क्ष्मामताडयत् कराभ्याम् तन्निनादेन प्राक्स्वनास्ते तिरोहिताः अट्टाट्टहासमशिवम् शिवदूती चकारः तैश्शब्दैरसुरास्त्रेषु शुम्भः कोपम् परम् ययौ दुरात्मम् तिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभीतम् देवैराकाश संस्थितैः शुम्भेनागत्य या शक्तिर्मुक्ता ज्वालातिभीषणा आयान्तीवह्नि कूटाभासानि रस्तामहोल्कया सिंहनादेन शुम्भस्य व्याप्तम् लोकत्रयान्तरम् निर्घातनिस्वनो घोरो जितवानवनीपते शुम्भमुक्तान् शरान् देवी शुम्भस्तत्प्रहितान् शरान् चिच्छेदस्वशरैरुग्रैः शतशोधसहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् स तदाभिहतो भूमौ मूर्च्छितो निपपातः
ततो निशुम्भः सम्प्राप्य चेतनामात्मकान्मुखः आजघान शरैर्देवीम् कालीम् केसरिणम् तथा पुनश्च कृत्वा बाहूणामयुतम् तनुजेश्वरः चक्रायुधेन दितितश्चादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेदतानि चक्राणि स्वशरैः सायकांश्च तान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वैहन्तुम् दैत्यसेना समावृतः तस्यापतत एवाशु गदाम् चिच्छेद चण्डिका खड्गेन शितधारेण स च शूलम् समाददे शूलहस्तम् समायान्तम् निशुम्भममरार्दनम् हृदि विव्याध शूलेन वेगा विद्धेन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्यस्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्रम् दंष्ट्राक्षुण्ण शिरोधरान् असुरांस्तां तथा काली शिवदूती तथा परान् कौमारी शक्ति निर्भिन्ना केचिन्नेषुर्महासुराः ब्रह्माणि मन्त्रपूतेन यतो येनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना वेतुस्तथा परे वाराही तुण्डघातेन केचिच्चूर्णीकृता भुवि खण्डम् खण्डम् च चक्रेण वैष्णव्यादानवाकृताः वज्रेण चैन्द्रीहस्ताग्रविमुक्तेन तथा परे केचिद्विनेशुरसुरा केचिन्नष्टा महाहवात् भक्षिताश्चापरे काली शिवदूती मृगाधिपैः ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये निशुम्भवधो नाम नवमोऽध्यायः। अथ दशमोऽध्यायः उत्तरचरित्रम् ध्यानम् ॐ उत्तप्त हेमरुचिराम् रविचन्द्रवह्निनेत्राम् धनुःशरयुताम् कुशपाशशूलम् रम्यैर्भुजैश्च दधतीम् शिवशक्तिरूपाम् कामेश्वरीम् हृदि भजामि धृतेन्दुलेखाम् ऋषिरुवाच निशुम्भम् निहतम् दृष्ट्वा भ्रातरम् प्राणसंहितम् हन्यमानम् बलम् चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलाबले पादुष्टे त्वम् मा दुर्गे गर्वमावह अन्यासाम् बलमाश्रित्य युध्यसे याति मानिनी देव्युवाच एकैवाहम् जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्तादेव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्यास्तनौ जग्मुरेकैवासीत्तदाम्बिका देव्युवाच अहम् विभूत्या बहुभिरिह रूपैर्यदा स्थिता तत्संहृतम् मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धम् देव्याः शुम्भस्य चोभयोः पश्यताम् सर्वदेवानामसुराणाम् च दारुणम् शरवर्षैश्चितैः शस्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका
बभञ्जतानि दैत्येन्द्रस्तत्प्रति घातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततश्च रशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा दधे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रम् च भानुमत् अभ्यदावत्तदा देवीम् दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गम् चिच्छेदचण्डिका धनुर्मुक्तैः श्रितैर्बाणैश्चर्म चार्ककरामलम् हताश्वस्त तदा दैत्यश्चिन्न धन्वा विसारथिः जग्राहमुद्गरम् घोरमम्बिकानि धनोद्यतः चिच्छेदापततस्तस्य मुद्गरम् निशितैः शरैः तथा विसोऽभ्यदावत्ताम् मुष्टिमुद्यम्य वेगवान् समुष्टिमातयामास हृदये दैत्यपुङ्गवः देव्यास्तम् चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीम् गगनमास्थितः तत्रापि सा निराधारा युयुधेन चण्डिका नियुद्धम् खेददा दैत्यश्चण्डिका च परस्परम् चक्रतुः प्रथमम् सिद्धमुनिविस्मयकारकम् ततो नियुद्धम् सुचिरम् कृत्वा तेनाम्बिका सह उत्पात्य भ्रामयामास चिक्षेप धरणीतले सक्षिप्तो धरणीम् प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तम् ततो देवी सर्वदैत्यजनेश्वरम् जगत्याम् पातयामास भित्त्वा शूलेन वक्षसि सगदा सुप्पपातोर्म्याम् देवी शूलाग्रवीक्षतः चालयन् सकलाम् पृथ्वीम् साब्धिद्वीपान् सपर्वतान् ततः प्रसन्नमखिलम् हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलम् चाभवन्नभः उत्पादमेघाः सोऽल्काये प्रागा संस्थे शमह्ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितम् जगुः अवादयंस्तथैवान्ये ननुतुश्चाप्सरोगणाः बभुः पुण्यासतावादा सुप्रभो भूद्दिवाकरः जज्वलुश्चाग्नयः शान्ता शान्ता दिग्जनितस्वनाः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये शुम्भवधो नाम दशमोऽध्यायः। एकादशोऽध्यायः उत्तरचरित्रम् ध्यानम् ॐ बालरविद्युतिमिन्दुकिरीटाम् तुङ्गकुचाम् नयनत्रययुक्ताम् स्मेरमुखीम् वरदाम् कुशपाशा भीतिकराम् प्रभजे भुवनेशीम् ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रेस्येन्द्रावलावह्नि पुरोगमास्ताम् कात्यायनीम् तुष्टुभुरिष्टुलाभाद्विका शिवक्त्राब्जविकाशिताशाः देवि प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरि देवि चराचरस्य
आधारभूता जगतस्त्वमेका मही स्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतदाप्यायते कृत्स्नमलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्या समस्तास्तव देवि भेदा श्रियः समस्ता सकला जगत्सु त्वयैकया मूरितमम्बयैतत्काते स्तुतिस्तव्यपरा परोक्तिः सर्वभूताय यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतास्तुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तु ते हंसयुक्त विमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भःक्षरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरी स्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारीरूपसंस्थाने नारायणि नमोऽस्तु ते शङ्खचक्रगदाशार्ङ्गगृहीत परमायुधे प्रसीद वैष्णवीरूपे नारायणि नमोऽस्तु ते गृहीतोग्रमहाचक्रे दंश्रो धृतव सुन्दरे वराहरूपिणि शिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोऽग्रेण हन्तुम् दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोऽस्तु ते शिवदूतीस्वरूपेण हत दैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तु ते दंष्ट्राकरालवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तु ते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तु ते मेधे सरस्वतिवरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते वयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोऽस्तु ते इनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुतानि वा असुरासृग्वसापङ्कचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वान्नता वयम् रोगानशेषानपहंसि तुष्टारुष्टादुकामान् सकलानभीष्टान् त्वामाश्रितानान्न विपन्नरानाम् त्वामाश्रिताह्याश्रयताम् प्रयान्ति एतत्कृतम् यत्कथनद्वयाद्यधर्मद्विषाम् देवि महासुराणाम् रूपैरनेकैर्बहुधा त्वमूर्तिम् कृत्वा मृगे तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चकात्वदन्या मम त्वगर्तेति महान्धकारे विभ्रामयत्येतदतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्यु बलानि यत्र
दावाननो यत्र तथाब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वं विश्वेश वन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय नोरभीतेर्नित्यै यथा सुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशु उत्पातपाकजनितां समहोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरयन्मनसेच्छथा तं वृणध्वं प्रयच्छामि जगतामुपकारकम् देवा ऊचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्यावुत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भव ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वै प्रचिन्तांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वै प्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमीकुसुमोपमाः ततो मां देवता स्वर्गे मर्त्यलोके च मानवाः सुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकाम् भूयश्च शतवार्षिक्या मना वृष्ट्या मनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययो निज ततः शतैननेत्राणाम् निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजाश्चताक्षीमिति माम् ततः ततोऽहमखिलम् लोकमात्मदेह समुद्भवैः हरिष्यामि सुराशाकैरावृष्टे प्राणधारकैः शाकम्भरीति विख्यातम् तदा यास्याम्यहम् भुवि तत्रैव च वधिष्यामि दुर्गमाख्यम् महासुरम् दुर्गा देवीति विख्यातम् तन्मे नाम भविष्यति पुनश्च यदा भीमम् रूपम् कृत्वा हिमाचरे रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानं ब्रमूर्तयः भीमा देवीति विख्यातं तन्मे नाम भविष्यति यदारुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्ख्येयषट्पदम् त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीति च मां लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरि संक्षयम् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्यास्तुतिर्नाम एकादशोऽध्यायः। द्वादशोऽध्यायः उत्तरचरित्रम् ध्यानम् ॐ विद्युद्दामसमप्रभाम् मृगपरिस्कन्धस्थिताम् भीषणाम् कन्याभिः करवारखेटविलसद्धस्ताभिरासेविताम्
हस्तैश्चक्रगदाशिखेटमिशिकांश्चापङ्गुनन्तर्जनीम् बिभ्राणामललात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्युवाच एभिस्तवैश्च मां नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम् मधुकैटभनाशं च महिषासुरघातनम् कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनम् शत्रुतो न भयं तस्य दस्युतो वानराजतः न शस्त्रानलतो योगात् कदाचित् सम्भविष्यति तस्मान्ममैदं माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत् उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रैतत्पठ्यते सम्यग् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतच्चरितमुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजां तथा कृताम् प्रतीक्षिष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम् शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैदन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् नृपवः संशयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाश्रमय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् सङ्घातभेदे शरणां मैत्रीकरणमुत्तमम् दुर्वृत्तानामशेषाणां बलहानिकरं परम् रक्षो भूतपिशाचानां पठनादेव नाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृत्सुचरिते श्रुते श्रुतं हरति पापानि तथा रोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितैयन्मे दुष्टदैत्यनिबर्हनम् तस्मिन् श्रुते वैरिकृतं भयं पुंसान्न जायते युष्माभिस्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तासु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्नि परिवारितः दस्युभिर्वावृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रान् यातो वा वने वावनहस्तिभिः राज्ञा क्रुद्धेन चाग्नप्तो वद्यो गन्धगतोऽपि वा आगूर्णितो वा वादेन स्थिरः पोते महार्णवे पतत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच
इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयता तेऽपि देवा निरातङ्का स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसिनि तस्मिन्महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषा पातालमाययुः एवम् भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनम् तैतन्मोह्यते विश्वम् सैव विश्वम् प्रसूयते सायाचिता च विज्ञानम् तुष्टा बुद्धिम् प्रयच्छति व्याप्तम् तयैतत् सकलम् ब्रह्माण्डम् मनुजेश्वरः महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यज स्थितिम् करोति भूतानाम् सैव काले सनातनी भवकाले नृणाम् सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तम् पुत्रांश्च मतिम् धर्मे गतिम् शुभाम् ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये फलस्तुतिर्नाम द्वादशोऽध्यायः। त्रयोदशोऽध्यायः उत्तरचरित्रम् ध्यानम् ॐ बालार्कमण्डलाभासाम् चतुर्बाहुम् त्रिलोचनाम् पाशाङ्कुशवराभीतीर्धारयन्तीम् शिवाम् भजे ॐ ऋषिरुवाच एतत्ते कथितम् भूपदेवी माहात्म्यमुत्तमम् एवम् प्रभावा सा देवी येदम् धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैः महाराज शरणम् परमेश्वरीम् आराधिता सैव नृणाम् भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सरथः सरराधिपः प्रणिपत्य महाभागम् तमृषिम् शंसितव्रतम् निर्विन्नोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदी पुलिन संस्थितः स च वैश्यस्तपस्तेऽपे देवी सूक्तम् परम् जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिम् महीमयीम् अर्हणाम् च क्रतुस्तस्या पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिम् चैव निजगात्रासृभुक्षितम् एवम् समाराधयतो स्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षम् प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूपत्वया च कुलनन्दन मत्तस्त्रपाप्यताम् सर्वम् परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमविभ्रंशन्यजन्मनि अत्रैव च निजम् राज्यम् हतशत्रुबलम् बलात् सोऽपि वैश्यस्ततो ज्ञानम् वव्रे निर्विन्नमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकम्
देव्युवाच स्वल्पैरहो भिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्म देवाद्विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्यत्वयायश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा विलषितं वरम् बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्ण्यर्भविता मनुः एवं देव्या वरं लब्ध्वा सुरतः क्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्ण्यर्भविता मनुः क्लीं ॐ इति श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये सुरत वैश्ययोर्वरप्रदानं नाम त्रयोदशोऽध्यायः ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै शान्तिः हरिः ओम्।